ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य अच्चसन्धिप्रकरणे भवामः। अस्य प्रकरणस्य अस्माकं क्रमे तत्र 49 पाठः अथवा 49 पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे अस्माभिः सर्वत्र विभाषा गोः इति सूत्रं प्रति एङः इति अनुवर्तते। एङः पदान्तात् अति इत्यस्मात् सूत्रात् तेन चित्रग्वग्रम् इत्यत्र प्रकृतिभावः न भवति। कुतः? यतः चित्रगु इति शब्दे सत्यपि गोशब्दः सति अपि गोशब्दे तस्य गोशब्दस्य एङन्तत्वं नास्ति, उकारान्तत्वम् अस्ति। अतः प्रकृतिभावः न भवति, अपि तु यणेव भवति इति। किञ्च तत्र लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति परिभाषायाः परिचयम् अवाप्य अस्माभिः ज्ञातं यत् हे चित्रगो अग्रम्, हे चित्रगोग्रम् इत्यत्र प्रकृतिभावः न भवति। एवं खलु? ततश्च तत्र पदान्ते इति कुतः उच्यते चेत् गोः इत्यत्र गो अस् इत्यवस्थायाम् अपदान्तस्य अपदान्तः गकारोत्तरवर्ती ओकारः प्रकृतिभावं यथा न प्राप्नुयात् तदर्थम् अत्र पदान्ते इत्युच्यते, अर्थात् पदान्तात् इत्यपि अत्र अनुवर्तते इत्यर्थः। ततः अस्माभिः अवङ्स्फोटायनस्य इति सूत्रं पठ्यमानम् आसीत्। तत्र अति इत्यस्य अनुवर्तनं न भवति। अन्याः अनुवृत्तिः अस्माभिः ज्ञाताः। सूत्रार्थश्च अचिपरे पदान्ते गोरवं वा स्यात् इत्येवं रीत्या तत्र विहितः। ततः गवाग्रम् इति रूपं साधितम्। तत्र गोः अवङ् इति आदेशः विकल्पेन, एवं खलु? अतः यस्मिन् पक्षे अवङादेशः न, तत्र तु गो अग्रम् इत्यत्र पूर्वरूपं सावकाशम्, अतः गोग्रम् इत्यपि रूपं पक्षे भवत्येव इति अस्माभिः कश्चन विशेषः अत्र पठितः। इदानीं गवाग्रम् इत्यत्र एव गो अग्रम् इत्यत्र इति अवस्थायां गो इत्यत्र विद्यमानः यः ओकारः तस्य स्थाने विहितः यः अव इति आदेशः, ततः गव अग्रम् इत्यवस्थायां सवर्णदीर्घे सति गवाग्रम् इति यः प्रयोगः, तद्विषये कश्चन विशिष्टः विचारः अस्माभिः आरब्धः वर्तते व्याख्यायां, यद्यपि मूले सः विचारः नास्ति। अतः सन्निपातपरिभाषाम् आदाय अग्रिमः विचारः क्रियमाणः अस्ति व्याख्यात्रा। स च विचारः अत्र अस्माभिः सामान्येन श्रोतव्यः अस्ति। विशेषेण तावत् शब्दाधिकारप्रकरणे तत्र रामाय इति
रूपसाधनवेलायां गेर्यः इति सूत्रसमये अस्माभिः सा परिभाषा विस्तरेण सूक्ष्मतया पठिष्यते मूले एव। तत्र एतावान् विषयः गते पाठे ऊनपञ्चाशे पाठे अस्माभिः पठितः। अधुना तावत् अच्सन्धिप्रकरणस्यास्य 50 पाठः आरब्धः भवति अथवा 50तमः पाठः आरब्धः भवति अस्माकं क्रमे। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः एवम् आसन्। गो अग्रम् इति स्थिते गकारात् ओकारस्यावङ्, गव अग्र इति स्थिते सवर्णदीर्घः एवम्। अग्रे कथयति पश्यन्तु। न च अग्रशब्दे अकारम् अचं परत्वेन आश्रित्य प्रवृत्तः अवङ् कथं तद्विघातकं सवर्णदीर्घं प्रवर्तयति इति। अवधानेन पुनः पङ्क्तेः अर्थम् इदानीम् अर्थदृष्ट्या पश्यन्तु। अग्रशब्दः वर्तते क्व गो अग्र इत्यवस्थायां। तस्मिन् अग्रशब्दे निमित्तं भवति अच्, सः च अकारः। तम् अकाररूपम् अचं परत्वेन आश्रित्य, एवं खलु, नाम परतः अपेक्षितः सः किन्निमित्तं, यदि अमङादेशः कर्तव्यः तदर्थं। कथयति परत्वेन आश्रित्य प्रवृत्तः अवङ् कथं तद्विघातकं, नाम एषः अवङ् तस्य विघातकं कथं स्यात्, नाम तस्य कस्य, अग्रम् इत्यत्र विद्यमानः यः अ इति। विघातकं नाम तस्य विनाशकं कथं स्यात्, तस्य विघातः कथं जायमानः अस्ति, नाशः कथं जायमानः अस्ति, सवर्णदीर्घेन जायमानः अस्ति। अतः अयम् अवङ् कथं तद्विघातकं सवर्णदीर्घं प्रवर्तयति इति। नाम एषः अवङ् यस्य सकाशात् उत्पन्नः अथवा यस्य साहाय्येन उत्पन्नः। कस्य साहाय्येन उत्पन्नः, अग्र इत्यत्र विद्यमानः यः अ तमाश्रित्य उत्पन्नः इत्यर्थः, एवं खलु। अतः एषः यः अवङ् वर्तते सः यस्य सकाशात् नाम यस्य साहाय्यद्वारा उत्पन्नः। यदि परतः अच् न स्यात् तर्हि किम् अयम् अवङादेशः भवितुम् अर्हति वा, न खलु, यतः निमित्तम् अच् अपेक्षितं। तर्हि यस्य सकाशात् अयम् अवङ् उत्पन्नः तस्य एव विघातकं सवर्णदीर्घं कथं वा प्रवर्तयेत्। यस्य साहाय्यं स्वीकृत्य अयम् अवङ् उत्पन्नः तेनैव सह एषः कार्तघ्न्यं कृतघ्नतां वा कथं कुर्यात्, आरूपेण कथं वा प्रवर्तयेत्। कुतः, का वा तत्र तादृशः कश्चन नियमः अस्ति वा, एवम् इति चेत् अस्ति। कः नियमः, अग्रे कथयति। सन्निपातपरिभाषाविरोधात्, काचित् परिभाषा अस्ति। सन्निपातलक्षणो विधिरनिमित्तं तद्विघातस्य इति अस्याः परिभाषायाः किञ्चित् नामसङ्कीर्तनं मया पूर्वस्मिन् पाठे अपि अन्ते कृतमासीत्। सामान्येन तस्याः परिभाषा, तां परिभाषां पुरतः लिखन्तु टिप्पणीपुस्तिकायां। तत्र मया यथा एकैकस्य पदस्य अर्थः उच्यमानः वर्तते तमर्थं पुरस्कृत्य तत्र बुद्धिं कुर्वन्तु। सन्निपातलक्षणः यः विधिः भवति, सन्निपातः नाम संयोगः, संश्लेषः, संयोगः लक्षणं,
वर्तते यस्य विधेः। यथा प्रकृते गोशब्दात् परतः यदा अ भवति तदा एव गो इत्यस्य ओकारस्य स्थाने अव इति आदेशः भवति। अतः प्रकृते गो इत्यस्य ओ परतः विद्यमानस्य च अ इत्यनयोः द्वयोः सन्निपाते सति सन्निपातः नाम उभयोः प्रसंगे सति अथवा उभयोः संयोगे सति, संयोग नाम हलोनन्तरः संयोगः इति न, उभयोः संश्लेषे सति अथवा उभयोः अत्र विद्यमानत्वे सति यः विधिः प्रवर्तते, सन्निपातलक्षणः विधिः, कः विधिः अत्र अवङादेशः। अवङादेशाय यत्र गो इत्यस्य ओकारः अपेक्षितः, अग्रम् इत्यस्य च अकारः अपेक्षितः। तर्हि सः विधिः अग्रे उच्यते, सन्निपातलक्षणः विधिः अनिमित्तं, सन्निपातलक्षणविधिरनिमित्तम् इति खलु उक्तं, तत्र एवमस्ति, विधिः अनिमित्तं नाम निमित्तं न भवति, कारणं न भवति। कस्य? तद्विघातस्य, तस्य विघातस्य, तस्य कस्य? तस्य सन्निपातस्य, नाम निमित्तादिना यः तत्र अवसरः तस्य कृते आगन्तुं लब्धः, तर्हि तत्र निमित्तं किं वर्तते? अग्रम् इत्यत्र विद्यमानः अ, एवं खलु। तर्हि तस्य अ इत्यस्य विघातम् अथवा नाशं कारयितुं न शक्नोति एषः अवङ् इति कथयति सन्निपातपरिभाषा। एवम् इति परिभाषायाः सामान्येन अर्थः भवद्भिः श्रुतः। नाम तस्याः प्रवृत्तिः अत्र अस्ति यदि तर्हि सवर्णदीर्घः न स्यात्। कुतः? यथा अयम् अकारं निमित्तीकृत्य उत्पन्नः अवङ् अस्य अकारस्य आरूपेण नाशं न कारयेत्। नाम अस्थाने यदि आ इति जातः सवर्णदीर्घरूपेण, तर्हि अ कथं स्थितः? तत्र अ तु न स्थितः, एवं खलु। अतः अत्र सवर्णदीर्घस्य प्रवृत्तिरेव न स्यात्। सन्निपातपरिभाषा विरोधात्, नाम परिभाषायाः अत्र प्रवृत्तिद्वारा सवर्णदीर्घस्य विरोधः स्यात्। तेन गवाग्रम् इति रूपं न स्यात्। यदि सवर्णदीर्घस्य प्रवृत्तिरेव न जायेत तर्हि तु गव अग्रम् इत्येव स्यात्, तत्तु अनिष्टम्। तर्हि तत्र उपायः उच्यते अग्रे, नाम एवं न वाच्यं, नाम एवं रीत्या यदि पूर्वपक्षिणा शङ्क्यमानं वर्तते तर्हि एतन्न वक्तव्यम्, इदन्न वाच्यं। यतः वाक्यस्य आरम्भं पश्यन्तु, वाक्यस्य आरम्भः कथं कृतः? न च अग्रशब्दे, एवं रीत्या वाक्यस्य आरम्भः कृतः। अतः एवं रीत्या न वाच्यम्, एवं न वक्तव्यम् इति उच्यते। कुतः? सन्निपातपरिभाषायाः अनित्यत्वस्य रामाय इत्यत्र वक्ष्यमाणत्वात् इति। नाम सन्निपातपरिभाषा अत्र सन्निपातपरिभाषायै अत्र यद्यदपेक्षितं तत्तत् सर्वम् अस्ति, तादृशी स्थितिः अस्ति, अङ्गीकुर्मः। परन्तु सा परिभाषा अनित्या वर्तते, सर्वत्र प्रवर्तते इति नास्ति, लक्ष्यं दृष्ट्वा प्रवर्तते। यत्र अपेक्षा वर्तते तत्र प्रवर्तते, यत्र तस्याः प्रवृत्तिद्वारा अनिष्टता उत्पद्यमाना भवति तत्र सा परिभाषा न प्रवर्तते, सा परिभाषा अनित्या वर्तते इति रामाय इति प्रयोगसाधनवेलायां तत्र चतुर्थीविभक्तेः एकवचने रामाय इति यः प्रयोगः, तस्य सिद्धिकरणवेलायां शब्दाधिकारप्रकरणे ङेर्याः इति सूत्रव्याख्यावसरे प्रपञ्चयिष्यते इति उच्यते। तर्हि अत्र भवतां मनस्सु जिज्ञासाः बह्व्यः उत्पन्नाः स्युः, अहं जानामि।
भोः सन्निपातपरिभाषायाः प्रयोजनं किम् इत्यादौ उच्यताम् इत्येतत् तत्सर्वम् अग्रे चिन्तयिष्यते, सद्यः न चिन्त्यते। केषाञ्चन शब्दानाम् अन्वाख्यानाय सन्निपातपरिभाषायाः अपेक्षा अस्ति, सा तत्र प्रवर्तते। परन्तु केषाञ्चन शब्दानाम् अन्वाख्यानव्यवस्थां कुर्वती एषा परिभाषा क्वचित् अनपेक्षितस्थले अपि प्रवृत्तिं कर्तुं गच्छति। परन्तु यदा अनपेक्षितस्थले इयं स्वीयां प्रवृत्तिं कर्तुम् उद्युक्ता भवति सन्निपातपरिभाषा, तदा एव अस्याः अनित्यत्वम् अस्माभिः युक्त्या प्रतिपाद्यते, प्रमाणैश्च प्रतिपाद्यते, ऋषिप्रमाणेन एव प्रतिपाद्यते। अतः किम् उदाहरणम् अस्याः परिभाषायाः? क्व च एषा परिभाषा न प्रवर्तते, क्व न प्रवर्तते तत्स्थलं तु अस्माभिः अत्रापि दृष्टमेव, गवाग्रमिति। रामाय इत्यत्रापि न प्रवर्तते, तद्विषये इतोपि विस्तरेण वयं तत्रैव द्रक्ष्यामः। अतः उभयथापि स्पष्टता तत्र भविष्यति। तदुत्तरप्रकरणेषु अपि बहुषु स्थानेषु एतां परिभाषामादाय अस्माभिः चिन्तनं करिष्यते। एवञ्च कश्चन विशिष्टः विचारः अत्र व्याख्यात्रा मूले अनुक्तोऽपि उक्तः। सद्यः श्रवणमात्रं केषाञ्चन भवत्सु जातं स्यात्, एतेन कश्चन वा संस्कारः बुद्धौ उद्गतः स्यात्, बुद्धौ उत्पन्नः स्यात्, पश्चात् इतोपि विस्तरेण अस्य विषयस्य स्पष्टता भविष्यति। अधुनैव यदि ज्ञेर्यः इत्यत्र सूत्रे अङ्कन्या पादटिप्पणीं कुर्वन्ति यत् मया, पुनः अवङ्स्फोटायनस्य इत्यत्र कृतः सन्निपातपरिभाषामादाय यः विचारः, सः विचारः पुनः तत्र गत्वा पूर्णतया अवगन्तव्यः अस्ति यदि एवं तत्र टिप्पणीं कुर्वन्ति। पश्चाच्च अत्र सन्निपातपरिभाषाविषयं पठित्वा पश्चाच्च अत्र भवन्तः यदि आगत्य द्रक्ष्यन्ति तर्हि पूर्णतया भवतां स्पष्टता भविष्यति। एवं किल? भवतु तर्हि इदानीं वयं सूत्रस्य प्रत्युदाहरणं प्रविशामः। तत्र कथयति पदान्ते किं, तस्यापि अनुवर्तनं भवति खलु, पदान्तात्। तत्र एङ्गः पदान्तात् इत्यत्र यद्यपि पञ्चम्यन्ततया अस्ति, परन्तु प्रकृते सप्तम्यन्ततया तत्र सूत्रार्थे निवेश्यते पदान्ते। तत्र विभक्तिविपरिणामव्यवस्था भवत्येव व्याख्यानबलात्। समीचीनम्। नाम अयम् अवङादेशः यदि पदस्य अन्ते वर्तते, गो इत्यस्य ओकारः तत्रैव, यथा गो अग्रं गवाग्रम् इत्यत्र, यदि तु पदस्य अन्ते नास्ति तत्र न, तदर्थं वदति। गवी, गवि इति गोशब्दस्य सप्तमीविभक्तेः एकवचनं भवति। कथयति अग्रे, व्याख्यातारं पश्यन्तु। गो इ इति स्थिते ओकारस्य पदान्तत्वविरहात् न अवङ् इति। सप्तमीविभक्तिः खलु, कः प्रत्ययः? ङि इति प्रत्ययः आयाति। तस्य किम् अवशिष्यते? इ इति अवशिष्यते। अतः गो इ इति स्थिते ओकारस्य, नाम तत्र ओकारः यः वर्तते तस्य पदान्तत्वं नास्ति, ओकारः तत् पदस्य अन्ते नास्ति, अतः पदं तु गवी अस्ति, तस्य च अन्ते इकारः अस्ति। गो इति पदं नास्ति, अतः तत्र विद्यमानः ओकारः पदस्य अन्ते अपि नास्ति। साक्षात् यतः गतसूत्रे गोः इति प्रत्युदाहरणमादाय चिन्तनं कृतमासीत्, तथैव अत्रापि वर्तते। समीचीनम्। यदि पदान्ते इति नोच्येत तर्हि गो इ इत्यवस्थायां गोस्थाने अवङादेशः भवति स्म। ग अवगव इ, पुनः गुणः गवे, सप्तमीविभक्तेः एकवचने गवे इति अनिष्टः प्रयोगः भवति स्म, यस्तु नापेक्षितः। एतदर्थं तत्र पदान्ते इत्युच्यते सूत्रार्थकरणवेलायाम्
अनुवृत्तितया यत्पदं स्वीकृतं तदादाय। अग्रे कथयति नापि पूर्वसूत्राभ्यां प्रकृतिभावपररूपे इति। नाम पूर्वसूत्राभ्यां तत्र पूर्वसूत्रे के एङि पररूपम् इति सर्वत्र विभाषागोः इति। एङि पररूपम् इत्यनेन तत्र पररूपं भवति। एङः पदान्ताद् अति क्षन्तव्यः, एङः पदान्ताद् अति इत्यनेन पूर्वरूपं भवति। तर्हि अत्र एषः एतेन प्रकृतिभावपूर्वरूपे इति वक्तव्यं व्याख्यात्र। यतः पूर्वसूत्रे के पश्यन्तु, 23अधिकशततमं सूत्रम् अवङ्स्फोटायनस्य सम्यक्, 22 सर्वत्र विभाषागोः इति सम्यक्, ततः पूर्वं तत्र एङः पदान्तादति 900तमं सूत्रमिति पूर्वं पठितं। समीचीनं। तत्र पररूपस्थलं तु भिन्नं। यतः कौमुदीक्रमे इतः पूर्वं यत् सूत्रद्वयम् अस्माभिः पठितं तेन तु पूर्वरूपं विधीयते, पररूपं न विधीयते। समीचीनम्। अपि च तत् 94तमं सूत्रं भवति। अतः अत्र किञ्चित् अस्माभिः व्याख्यायां व्याख्यातुः परिष्कारः कर्तव्यः एव। किम् उक्तवान् सः? नापि पूर्वसूत्राभ्यां प्रकृतिभावपररूपे, प्रकृतिभावस्तु सम्यक् अस्ति, परन्तु पर इत्यस्य स्थाने धैर्येण भवन्तः पूर्व इति योजयन्तु। मम हस्ते यत् प्रकाशनम् अस्ति तत्र पर इति लिखितं जातम् अस्ति, तस्य स्थाने पूर्व इति योजयन्तु। एवं खलु? यतः कथञ्चिदपि अत्र पररूपस्य तु प्रसङ्गः एव नास्ति, एङि पररूपम् इति न च सा स्थितिः अत्र वर्तते। अत्र तु पूर्वरूपस्य एव प्रसङ्गः वर्तते। अतः तद्बुद्धौ स्थापयन्तु। तर्हि किं कथयति? न पूर्वसूत्राभ्यां प्रकृतिभावपररूपे, प्रकृतिभावः केन? सर्वत्र विभाषागोः इत्यनेन तन्न भवति। अपि च ततः अपि पूर्वम् एङि पररूपम् इत्यनेन पररूपं क्षन्तव्यः, एङः पदान्ताद् अति इत्यनेन पूर्वरूपमपि न भवति। एवं खलु? कस्याम् अवस्थायां? गो अग्रम् इत्यत्र। एवं खलु? कुत्र? गो इ, गव इ इति खलु स्थितिः उच्यते तत्र। नाम अत्र अवङ् न भवति इति स्पष्टीकृतं। अवङ् न भवति, नाम गवि इत्यत्रैव अयं विचारः प्रचलति। अवङ् न भवति इति तु स्पष्टीकृतं। प्रकृतिभावोऽपि न भवति, न च पूर्वरूपं भवति गो इ इत्यवस्थायां। तर्हि किं भवति? कथयति किन्तु अवादेशः एव भवति। गो इत्यत्र ओ यः वर्तते तस्य स्थाने अवादेशः गव इ गवि इति भवति। एवं खलु? किमर्थं सर्वत्र विभाषागोः इत्यनेन प्रकृतिभावः भवितुं नार्हति? यतः अत् परतः नास्ति, वा न वा? परतः तु इ अस्ति। अपि च एङः पदान्तादति इत्यनेन अपि पूर्वरूपं कुतः न भवितुमर्हति? यतः तदर्थमपि परतः अत् अपेक्षितम्, अति इति। अतः प्रकृतिभावपररूपे अपि न भवतः इति। अग्रे कथयति अतीत्यनुवृत्तौ तु गवेश इत्यादि न सिद्ध्येत्। नाम अति इत्यस्य अनुवर्तनं यदि एतत् सूत्रं प्रति स्वीक्रियेत, पूर्वमेव तत्र उक्तं खलु अति इति निवृत्तं। यदि अति इति अनुवृत्तिः अत्र स्वीक्रियेत तर्हि गवाम् ईशः गवेशः, गो ईश इत्यवस्थायां गस्थाने अवङादेशः न सिद्ध्येत्। कुतः? यतः परतः अत् नास्ति, परतः तु इ अस्ति।
अतः एव तत्र गवेष इत्यादीन् प्रयोगान् दृष्ट्वैव तत्र व्याख्यानं क्रियते यद् अत्र अति इत्यस्य अनुवर्तनं नापेक्षितम् अनपेक्षितम् अस्ति इति। समीचीनम्। इति कश्चन विशेषः अत्र उक्तः अस्मिन् प्रत्युदाहरणे। अग्रे कथयति व्यवस्थितेति। मूले पश्यन्तु। व्यवस्थितविभाषया गवाक्षः इत्युच्यते। एवं खलु? नाम व्यवस्थितविभाषाद्वारा गवाक्षः इत्यपि पक्षे रूपं भवति इत्यर्थः। तत्र कथयति नाम व्यवस्थितविभाषा इत्यस्य कः अर्थः? तत्र पूर्वम् एतावता अस्माभिः विभाषायाः कानिचन स्वरूपाणि पठितानि। विभाषा नवेति विभाषा इत्यत्र प्राप्तविभाषा, अप्राप्तविभाषा, प्राप्ताप्राप्तविभाषा। वस्तुतः प्राप्तविभाषा अप्राप्तविभाषा एतद्वयं प्राप्ताप्राप्तविभाषा इत्यनेनापि व्यवह्रियते। उभयत्र विभाषा। समीचीनं। प्राप्तविभाषा, अप्राप्तविभाषा, प्राप्ताप्राप्तविभाषा अर्थात् उभयत्र विभाषा। एवं त्रिधा विभाषाः पठिताः। चतुर्थः भेदः तत्र व्यवस्थितविभाषा इत्यपि भवति। व्यवस्थितविभाषाविषये काचित् चर्चा लाघवेन नवेति विभाषा इति सूत्रपठनस्य समये कृता आसीत् इति अहं स्मरामि। विशेषस्तु अत्रास्ति उच्यमानः व्यवस्थितविभाषा इति। अतः तत्र व्यवस्थितविभाषा या वर्तते सा का भवति तद्विषये इदानीं वयम् अत्र ज्ञास्यामः। सत्यं नवेति विभाषा इत्यत्र अस्याः किञ्चित् प्रसङ्गवशात् मया इदमपि उक्तम् आसीत् यत् वयम् अवङ्स्फोटायनस्य इत्यत्र व्यवस्थितविभाषाविषये विस्तरेण ज्ञास्यामः। अतः सः समयः अधुना आगतः वर्तते। कथयति नाम गवाक्षः इति यः प्रयोगः वर्तते सः व्यवस्थितविभाषा अस्ति। एषा का प्रकृते अवङ्स्फोटायनस्य इति। यतः अत्रापि विभाषा इति अनुवर्तते खलु सर्वत्र विभाषागोः इत्यतः। अतः व्यवस्थितविभाषा अस्ति इति कारणात् गवाक्षः इत्यत्र विकल्पेन अवङादेशः न भवति अपितु नित्यतयैव अवङादेशः भवति। नित्यतया प्रवृत्तिः कारणीया वा विकल्पेन कारणीया वा इति व्यवस्थितविभाषा तत्र प्रयोगं दृष्ट्वा व्यवस्थां करोति इत्यर्थः। तदेव कथयति अग्रे व्याख्यातारम् अनुसरन्तु। क्वचिद् भवति इत्यंशे एव प्रवर्तते। एवं खलु? नाम तत्कार्यम् अथवा सः विधिः तत्तत्प्रसङ्गे यत्र विभाषाग्रहणं कृतं वर्तते तत्र क्वचित् भवति इत्यंशे एव प्रवर्तते। नाम तत्कार्यं क्वचित् तु भवत्येव। अग्रे कथयति क्वचित् तु न भवत्यंशे एव। नाम क्वचित् तत्कार्यं सुतरां न प्रवर्तते। प्राप्यमाणं सदपि न प्रवर्तते। क्वचित् उभयं नाम क्वचित् तत्कार्यं यथा प्रकृते अवङ् एवं समन्वयनं कुर्वन्तु। नाम क्वचित् भवति इत्यंशे एव प्रवर्तते। नाम क्वचित् अवङ् भवति, क्वचित् तु न भवत्यंशे एव प्रवर्तते। क्वचित् सः अवङ् सर्वम् अस्ति तथापि न प्रवर्तते। नाम निमित्तादिकं सर्वं वर्तते तथापि न प्रवर्तते। क्वचिदुभयं नाम क्वचित् सः अवङ् प्रवर्तते अपि पक्षे नापि प्रवर्तते। एवमपि क्वचित् भवति। इत्येवं लक्ष्यानुसारेण नाम लक्ष्यं दृष्ट्वा व्यवस्थया प्रवृत्ता विभाषा खलु। नाम
लक्ष्यस्य व्यवस्थां दृष्ट्वा प्रवृत्ता या विभाषा सा व्यवस्थितविभाषा भवति। विभाषा व्यवस्थितविभाषा सर्वत्र विभाषा गोः इत्यत्र आश्रीयते। सर्वत्र विभाषा गोः इत्यत्र उच्यते, नाम तत्र आश्रीयते। ततश्च गवाक्षः इत्यत्र नित्यम् अवङ् इत्यर्थः। एवं खलु, तत्र गवाक्षः इत्यत्र नाम पक्षे यतोहि सर्वत्र विभाषा गो इत्यत्र या विभाषा उच्यमाना अस्ति सा एव खलु अवङ्स्फोटायनस्य इत्यत्रापि प्रवर्तते, परन्तु सा व्यवस्थितविभाषा वर्तते, प्रयोगं दृष्ट्वा प्रवर्तते। गो अक्षः इति प्रकृतिभावं सा परिभाषा न करोति, अपि तु नित्यतया अवङ्मेव प्रापयति, तत्र विकल्पं नोपस्थापयति। कुतः? अतः एव सा व्यवस्थितविभाषा अस्ति इति कारणात्। अतः नित्यम् अवङ् भवति। गो अक्षः इति प्रयोगः न भवति, गवाक्षः इत्येव प्रयोगः भवति इत्यर्थः। एवं किल। इदञ्च देवत्रातो गलोग्राः इति योगे च सद्विधिः मिथस्तेन विभाष्यन्ते गवाक्षः संशितव्रतः इति शाच्छोरन्यतरस्याम् इति एकं सूत्रं वर्तते। शाच्छोरन्यतरस्याम् इति सूत्रे भाष्ये स्पष्टं, नाम शाच्छोरन्यतरस्यां, तत्र अन्यतरस्याम् इति पदं विभाषार्थे प्रयुक्तं वर्तते। तथापि तत्सूत्रं विकल्पेन लक्ष्यं दृष्ट्वा विकल्पेन स्वकीयं कार्यं न करोति। अतः तत्र स्पष्टीकरणं कुर्वन् भाष्यकारेण तत्र केचन शब्दाः परिगण्यन्ते यत्र व्यवस्थितविभाषया कार्याणि भवन्ति, ते अस्यां कारिकायां परिगणिताः। देवत्रातो गलोग्राः इति योगे च सद्विधिः मिथस्तेन विभाष्यन्ते गवाक्षः संशितव्रतः इति। तत्र परिगणितेषु गवाक्ष इति शब्दोऽपि वर्तते। अतः एतानि उदाहरणानि यत्र यत्र सूत्रे उपस्थितानि भवन्ति तत्तत् सूत्रेण यदि विभाषया कार्यम् उच्यमानं वर्तते, तथापि तत्र पाक्षिकं कार्यं तत्र तेषां शब्दानां सन्दर्भे न प्रवर्तते, यथा गवाक्षः इति वर्तते। अत्र अवङादेशः प्रकृतिभावः पाक्षिकः प्राप्यमाणः वर्तते, तथापि न प्रवर्तते। कुतः? सा व्यवस्थितविभाषा वर्तते, लक्ष्यं दृष्ट्वा प्रवर्तते। यदि लक्ष्यं गो अक्षः इत्यपि अभविष्यत् तर्हि एषा परिभाषा प्रवर्तते स्म, परन्तु गो अक्ष इति लक्ष्यमेव नास्ति, अतः एषा परिभाषा तत्र विकल्पं न प्रवर्तयति। एतादृशः कश्चन विशिष्टः अधिकारः व्यवस्थितविभाषाणां सविधे एव भवति। सा च एषा च अथवा अमुकविभाषा व्यवस्थितविभाषा वर्तते इति निर्णयः अपि अस्माभिः लक्ष्यानुरोधेन एव क्रियते, भाष्यादि प्रामाण्यपूर्वकमेव क्रियते इति अस्माभिः तत्र बुद्धौ स्थापनीयं भवति। समीचीनम्। एवं रीत्या व्यवस्थितविभाषायाः किञ्चन भवति स्वरूपम्। एतावदुक्त्वा अग्रे रूपं साधयति। गवाक्ष इति कथयति। गवाम् अर्थात् किरणानाम् अक्षि इव विग्रहः, किरणानाम् अक्षि इव गवाक्षः। तत्र उपमिदं व्याघ्रादिभिः सामान्या प्रयोगे तेन समासः अत्र वक्तव्यः इति मम भाति। तत् सूत्रमेकवारं पश्यन्तु। भवतु। गवाम् अर्थात् किरणानाम् अक्षि इव
गवाक्षः इत्युच्यते। तर्हि का स्थितिः जायते? गो अक्षी। तदनन्तरम् अक्षणो दर्शनात् इत्यनेन सूत्रेण तत्र समासान्तः अच् इति प्रत्ययः भवति। गो अक्षि भत्वात् अक्षि इत्यत्र विद्यमानस्य इकारस्य लोपः भवति। गो अक्षि गो अक्ष अवङादेशः। ग अव गव अक्ष। गव अक्ष इत्यवस्थायां सवर्णदीर्घः गवाक्ष। एवं खलु? तर्हि अत्र अक्षिशब्दस्तु नपुंसके अत्र वर्तते तत्पुरुषः। एवं खलु? तर्हि कुतः गवाक्षम् इति नोच्यते? पुंस्त्वं कुतः इति चेत् तदग्रे कथयति। पुंस्त्वं लोकात्। लोके तथा नाम संस्कृतलोके अस्य पुल्लिङ्गे एव व्यवहारः। लिङ्गं लोकादपि गृह्यते। अतः गवाक्षः इत्येव तत्र उपयुज्यते। लोकस्य च व्यवहारः कोशकारैः स्वस्वकोशेषु क्रोडीकृतः भवति। अतः कोशस्य अग्रे उदाहरणं कथयति। वातायनं गवाक्षः स्यात् इत्यमरः। अमरकोशकारः एवं रीत्या तत्र कथयति। अग्रे एतावानेव विशेषः अस्माकम् अवङ्स्फोटायनस्य इत्यस्मिन् सूत्रे वर्तते। समीचीनम्। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रं भवति एवम्। इन्द्रे च तत्र गोः अवङ् अचीत्यनुवर्तते इति वदति व्याख्याता। ततः पूर्वं पदच्छेदे पदपरिचये कश्चन विशेषः नास्ति। भवन्तः स्वयमपि ज्ञातुं शक्नुवन्ति। इन्द्रे इत्यत्र सप्तमी विभक्तिः वर्तते। इन्द्र इति शब्दस्य एकवचनञ्च। च इति अव्ययपदं वर्तते। समीचीनम्। अतः तत्र अनुवृत्तयः काः काः तत् कथयति। नाम सर्वत्र विभाषा गोः इत्यतः गोः इति आयाति। अवङ्स्फोटायनस्य इत्यतः अवङ् इति लभ्यते। इको यणचीत्यतः अचीत्यनु वर्तते इति कथयति। तदाह गोरिति सूत्रार्थं पश्यन्तु। गोः अवङ् स्यादिन्द्रे इति। नाम गोशब्दस्य यः ओकारः तस्य अलोन्त्यस्य इति परिभाषया अवङादेशः भवति। कदा? इन्द्रे। नाम इन्द्रशब्दः यदा परतो भवति तदा। समीचीनम्। कुतः इदं सूत्रं सर्वमपि अवङ्स्फोटायनस्य इत्यनेन सिद्ध्यति एव खलु अवङादेशः इति चेत् कथयति अग्रे। विकल्पनिवृत्त्यर्थः पुनरारम्भः इति। नाम विकल्पः निवृत्तः भवतु, तदर्थम् अयं पुनः आरम्भः उच्यते। नाम विकल्पेन अत्र अवङादेशः नापेक्षितः। अतः इन्द्रे च इति विशेषेण पुनरारब्धः कृतः। सिद्धे सति आरभ्यमाणः विधिः नियमाय भवति। गो इन्द्र इत्यत्र अवङादेशः अवङ्स्फोटायनस्य इत्यनेनैव सिद्धः, परन्तु विकल्पेन सिद्धः। विकल्पस्तु नापेक्षितः। अतः अयमारम्भः ज्ञापयति यत् इन्द्रशब्दे परतः निश्चितयैव अवङादेशः स्यात्। एवं खलु? अतः गो इन्द्र अवादेशे गव इन्द्र गवेन्द्र इति भवति रूपं सिद्धं। समीचीनम्। गुणे सति गवेन्द्रः इति रूपं सिद्धं भवति। एवं खलु? एवञ्च अयं कश्चन विशेषः अस्मिन् सूत्रे वर्तते। अत्र कदाचित् भवतां बुद्धौ इदमपि आगच्छेत् यद्भोः यथा गवाक्षः व्यवस्थितपरिभाषाद्वारा साधितः तद्वत्
गवेन्द्रः इत्यपि साधयितुं शक्यते खलु व्यवस्थितविभाषया, वा न वा? तदेव अत्र अस्मिन् विषये तत्त्वबोधिनीं पश्यन्तु किं कथयति। इन्द्रे च कथयति आरम्भसामर्थ्यान् नित्यमिदं कथयति। इदञ्च सूत्रं त्यक्तुं शक्यं, नाम एतत् सूत्रं न क्रियते तथापि चिन्ता नास्ति। अन्यार्थं स्वीकृतेन व्यवस्थितविभाषाश्रयणेन एव इष्टसिद्धिरित्याहुः। नाम व्यवस्थितविभाषया एव एतत् साधयितुं शक्यते खलु। कृतप्रगृह्याः इति सूत्रात् अव्यवहितपूर्वः। अस्तु अस्तु, इतः अग्रिमं प्रकरणमारब्धं। नाम व्यवस्थितविभाषया अपि अस्य सिद्धिः भवितुम् अर्हति, परन्तु एतादृशसन्दर्भे ऋषिः पाणिनिः स्वतन्त्रः। व्यवस्थितविभाषया अपि साधयितुं शक्यते इति अस्माभिः पश्चात् तर्कबुद्ध्या ज्ञायते, परन्तु प्रकारान्तरेण सिद्धिः भवति वा न वा इति कश्चन अवसरः एवम् अतिरिक्तवचनप्रदानेन अस्माकं कृते ग्रन्थकारेण दीयमानं भवति तदा तदा। इति एतावान् विशेषः इन्द्रे च इति सूत्रगतः भवति। समीचीनम् इति वयम् अद्यतनपाठस्य उपसंहरणम् अत्रैव कुर्मः। श्वः प्रभृति अच्चसन्धौ विशिष्टा व्यवस्था, अच्चसन्धौ प्रकृतिभावव्यवस्था अस्माभिः पठिष्यते अग्रे। प्रकृतिभावे, तत्र प्रकृतिभावः अच्सन्धिप्रकरणे विद्यमानं किञ्चन अवान्तरप्रकरणं भवति। अतः तत्रापि महान्तः केचन विचाराः वर्तन्ते, तान् विचारान् वयं प्रकृतिभावप्रकरणे करिष्यामः। ततः परम् अस्माकं सन्ध्यन्तरप्रवेशो भविष्यति। अतः अद्य तावत् वयम् अत्रैव 50 पाठस्यास्य उपसंहरणं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अच्सन्धिप्रकरणस्यास्य 50 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।